Namaste devotees. Today I am going to chant a very powerful Lord Vayuputra, that is Lord Hanuman mantra. This mantra is told by Lord Shiva, and by listening to this mantra for complete 108 times, negative energies will be destroyed and positive energies will increase. Sins will be destroyed, all types of fears will be removed, and also difficulties will be removed. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Jai Hanuman Jai Shri Ram. एवं ध्यायेन्नरो नित्यं सर्वपापैः प्रमुच्यते पाशाङ्कुशाभयकरं धृतटङ्कं नमाम्यहम्। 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 एवं ध्यायेन्नरो नित्यं। नित्यं सर्वपापैः प्रमुच्यते। पाशाङ्कुशाभयकरं धृतटङ्कं नमाम्यहम्। एवं ध्यायेन्नरो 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 नित्यं सर्वपापैः प्रमुच्यते। पाशाङ्कुशाभयकरं धृतटङ्कं नमाम्यहम्।